ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతః న శృణ్వన్నోతిభిశ్చేదసాదనం प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरि ओम्. भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुभागुंसस्तनूभिः यशेम देवहितं यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांति. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरतात् अवदक्षिणातात् अवचोर्ध्वतात् अवाधरतात्. सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निधो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्तु वरों. गणादि ऐं पूर्वमुच्चार्य वर्णादि ऐं सदनन्तरम् अनुस्वारः परधरः अर्धेहेन्दुलसितं तारेण रुद्धं ये तत्तममनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाहान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता. ओम गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमण्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः. ओम निधनपतये नमः.
निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गगुस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरे एभ्योत्थघोरे एभ्यो घोरघोरतरेभ्यः सर्वे एभ्यः सर्वशर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णवक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रणहाय विद्महे तीक्ष्णदक्ष्टाय धीमहि तन्नो नारदीघुम प्रचोदयात् भास्कराय विद्महे मधुदिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात् साईरामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् मेधा देवी दुषमाना आगात् विश्वासी भद्रासुमनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहत्पदेम विदते सुवीराः त्वया जुष्टऋषिर्भवति देभि त्वया ब्रह्मागतश्रीरृतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वत्रविनो न मेधे मेधाम् इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना बुभावा दत्तां पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जगन्मनः देवी ईं मेधा सरस्वती रामां मेधा सुरभिर्जुषतागु स्वाहा अमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशघम्याम् ऊर्जस्वती पयसा पिन्वमाना समां मेधा सुप्रतीकाजुषन्तां मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् जातवेदस्य सुनवाम सोममराति यतोरिदः दिवेदः सनः परसदति दुर्गानि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपदा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी गुं शरणमहं प्रपद्ये सुतर्दसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वा पूष्टवृत्तिबहुलानुवर्विभवातोकायतनयाजसंयोः विश्वानि नो दुर्गः जातवेदस्यन्दन्ननावादुरितादिपर्षि अग्नेय त्रिवन्मनसा गृणानो ओस्माकं बोध्यविदा तरुणां प्रदनाजितगं सहमानभुग्रमग्निगुमुवे परमा सदस्थाद् सनः परसदतु दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषकमीट्वत्वरिसुना सहो दानव्य सदस्ति
स्वांचा आग्नेर्तरुवं विप्रय स्वास्वभ्यं च सौभगमागितस्व गोभिर्जुष्टपगिजो निषिक्तं तमेन्द्रविष्णोरुणसञ्चरेम नागस्य पृष्ठमदा नो वैष्णवीं लोकहिमादिगन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं षाट्पदगुं शिवमच्युतं नारायणं महात्म्येयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते विवा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवं पद्मकोशप्रतिघाषकं हृदयं चाप्युतोमुखम् अतो निश्चापितस्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भत्याघोषसन्निभं तस्यान्ते सुतरगं तोष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्तिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः प्रियोर्धमदश्यायीरस्मयस्य सन्तता सन्तापयदिष्वन् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखानियो ऊर्ध्वा व्यवस्थितः नीरदो यदमध्यस्था विद्युल्लेखे भास्वरः निवारशुगवत्तन्वीपीता भास्वत्यनुपमा तस्या आशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्रत्वोक्तरः परमेश्वराड् ऋतुगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यबौधोधयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैषु शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातभतयानो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तर्वासन्तमया गिरिशन्ताभिजागशीः यामिषुङ्गिरिशन्तः ते बिभर्त्यस्तवे शिवाङ्गिरिधृतां कुरु माहिगुं ते पुरुषं जगते शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नस्तर्वमिज्जगदयक्ष्मगुं सुमना असदे अध्यवोचदधिभक्ता प्रथमोऽत्यव्योऽभिषगे अही कुष्ठ सर्वाञ्जम्भयन् सर्वा आश्चयातु धान्या असौ यस्ताम्रो अरुण उदभभ्रस्वमङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रतो वै शागुं हेड ईमहे असौ यो भदर्पथि नीलग्रीवो विलोहितः उदयनं गोपा अदृशन्नदृशन्नदहार्यः उदयनं विश्वा भूतानि दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राच्छाय मीडुषेः अधो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चतन्वनस्तं वयोराग्नियोर्जाम् या सदेहस्तैषवः पराता भगवो वप अवदत्यधनुस्त्वगुं सहस्राक्षसुते सुते निशीर्षाणामुखाशिवो नः सुमना भव विद्यन्दरुर्गवर्धिनो विशुल्यो बाणवागुं हुता अनेधन्नस्तेषमहापुरुष्य निषङ्गतिः या देहे दुर्मीदुष्टमहस्ते बभूव धेनुः तयास्मान् विश्वधस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवेः उभाभ्यामुदधे नमो बाहुभ्यां तव धन्वने परिधेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यैर्दुष्टभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ
हर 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 ओम नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो हन्त्रे दहनीयते च नमो ऋषेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रसरणाय चोत्तरणाय च नमः धार्याय च नाभ्याय च नमः शस्याय च वेन्याय च नमः सिगत्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् संच मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे धूश्च मे बृहश्च मे श्रेयं च मे रयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे रामयश्च मे जीवादश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे शुभं च मे शयनं च मे शोषा च मे सुधिनं च मे ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सरोवरं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्बोधं यश्च भव्यं वदामृतत्वशेषाणः यदन्नेनाधिरोहति एतावाणस्य महिमा अदोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्तोदयेत् पुरुषः पादोऽस्येहाद्भवात् पुनः ततो विश्वं वक्रामत् शासनानशनेऽपि अस्मात् विराडजायत विराजोऽधिपूरुषः सजाधोऽत्यरिष्टत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषाः देवायज्ञमसन्मतः वसन्तो अस्यासीदाध्यम् ग्रीष्मयुत्मः शरद्दभिः सप्तास्यासन्महृदयः ह्रस्सप्तक्समिदकृताः देवायत्यज्ञन्तन्वानाः अभद्रन् पुरुषं वशुं तं यज्ञं बलेदे प्राक्षन् पुरुषं जानमकृतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वभूतः सम्प्रतं बृहदाज्यं पशुधृष्टागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश ये तस्माद्यज्ञात् सर्वभूतः वचस्सामानि सज्जरे छन्दागुंसि जग्धुरे तस्मादजायत तस्मादश्वा अजायन्त हे केशो भयाततः गावो हलग्धुरे तस्माज्जाता अजावयः यत्पुरुषं वदतुः अधिताभ्यकल्पयन् मुखं यमस्य तौ बाहु काहुर्वादा उच्छेदे ब्राह्मणोः स्वमुखमासीत् बाहुराजन्यकृतः ऊरूतस्य यत्वैश्च अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो जायत मुखादेन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षम् विष्णोऽव्यो समवर्तन अभ्यां भूमिर्दशस्तोत्रात् तथा लोकागं न कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसश्च
वस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा विमदति यदास्ते दाता पुरस्ताद्मुदाजहार भक्तप्रविद्वान् प्रतिसत्सहस्रदा त्वमेवं विद्वान् अमृतः भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयन्तु देवाः तानि धर्माणि प्रमाण्यासन् ते हनाकं महिमानि सतन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय ॐ अभ्यः सम्भूत पृथिव्यै रथाक्ष विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्धेः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् अमृतः भवति अन्यपन्था विद्यते ह्यनाय प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य ते रामर्यानन्ति योनिं परे तेनां पदमिच्छन्ति भेदः यो देवेभ्यः दपति यो देवानां पुरोहितः ॐ यो देवेभ्यो जातः नमो ऋजाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वदेः एष ते लक्ष्मीश्च पत्न्यौः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनुष्याणाम् अमुं मनुष्याणाम् सर्वं मनुष्याणाम् तच्छय्यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णोऽस्तु द्रुपदे पञ्चदुष्पदे ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं सम्यतां देवनारायणि नमोऽस्तुते यदर्कविन्दमात्राणि पदपादाक्षराणि च योनानि च अतिरिक्तानि समस्तसाईश्वरः अवराधसहस्राणि इयन्ते हर्निशम्मयः दासोऽयमिति मामत्वा समस्मसाईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम अस्माद्कारुण्यभावेन रक्ष रक्षसाईश्वरः ॐ दत्तश्रीसाईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः
माता जगदम्बे, जय माता जगदम्बे, जय माता जगदम्बे, जय माता जगदम्बे, भवानी जय जगदम्बे, दुर्गा माता जय जय अम्बे, जय जय अम्बे, जय जय अम्बे, जय जय अम्बे, चरणों में शीश नवाओ, आरती तेरी उतारो, माता जगदम्बे, जय माता जगदम्बे, जय माता जगदम्बे, जय माता जगदम्बे, जय माता जगदम्बे, भवानी जय जगदम्बे, माता जय जय अम्बे, जय अम्बे, जय जय अम्बे, जय जगदम्बे, तेरे चरणों में शीश नवाओ, आरती तेरी उतारो, आरती तेरी उतारो, आरती तेरी उतारो, आरती तेरी उतारो, जय अम्बे, जय जय अम्बे, जय जय अम्बे, बोलो जय जय अम्बे, जय जय अम्बे, जय जगदम्बे, माता जगदम्बे। Ramachandra, Jai Ramachandra, Raghuveer Nabhi
शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो हर हर हराय नमो हर हर शिव शिव शिवाय नमो हर हर महादेवा हर हर महादेवा शिवाय नमो ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो डम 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 डमरू बाजे धीमी तक मृदंग बाजे शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो डम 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 डमरू बाजे धीमी तक मृदंग बाजे ओ डम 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 डमरू बाजे धीमी तक मृदंग बाजे हर हर महादेवा हर हर महादेवा हर हर महादेवा ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो रामचंद्र रघुवीर रामचंद्र रणधीर रामचंद्र रघुवीर रामचंद्र रणधीर रामदूत हनुमंता रामदूत हनुमंता
हनुमान की जय। धीर धीर शूर हनुमान की जय। पवन पुत्र आंजनेय हनुमान की जय। धीर धीर शूर हनुमान की जय। राम नाम जपत हनुमान की जय। राम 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 नाम जपत हनुमान की जय। सीता शोक नाश करण हनुमान की जय। सीता शोक नाश करण हनुमान की जय। धीर धीर शूर हनुमान की जय। पवन पुत्र आंजनेय हनुमान की जय। धीर धीर शूर हनुमान की जय। राम नाम जपत हनुमान की जय। राम नाम जपत हनुमान की जय। राम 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 नाम जपत हनुमान की जय।
शूर हनुमान की जय। शांति शांति शांति। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। ओम शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।